तस्माद्यज्ञात् सर्वहुतः रजस्सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यस्तस्मादजायत तस्मादश्वा अजायन्त ये देशो भयाततः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् यदधुः व्यकल्पयन् मुखम् किमस्य कौ बाहो कामोरूपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहोराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च।